अतितोत महरालये यदा आस्ति तोथ महरालये यदा शेषवक्र दहनोष्मनार्द्यते शेषवक्र दहनोष्मनार्द्यते ईयते भवदु पाश्रयस्तदा ईयते भवदु पाश्रयस्तदा वेदसः पदमतः पुरैव वा वेदसः पदमतः पुरैव वा नाउ अगेन लेट अस रिपीट आस्तितोत महरालये यदा आस्ति तोथ महरालये यदा शेषवक्र दहनोष्मनार्द्यते शेषवक्र दहनोष्मनार्द्यते ईयते भवदु पाश्रयस्तदा ईयते भवदु पाश्रयस्तदा वेदसः पदमतः पुरैव वा वेदसः पदमतः पुरैव वा नाउ लेट अस सिंग लाइन बाय लाइन ओके स्लोली आस्तितोत महरालये यदा शेषवक्त्र दहनोष्मनार्द्यते आस्तितोत महरालये यदा शेषवक्त्र दहनोष्मनार्द्यते ईयते भवदु पाश्रयस्तदा वेदसः पदमतः पुरैव वा ईयते भवदु पाश्रयस्तदा वेदसः पदमतः पुरैव वा Now again let us repeat the sloka line by line slowly. Asti tota maharalaye yata sheshavaktra dahanoshmanardyate Asti tota maharalaye yata शेषवक्त्र दहनोष्मनार्द्यते ईयते भवदु पाश्रयस्तदा वेदसः पदमतः पुरैव वा ईयते भवदु पाश्रयस्तदा वेदसः पदमतः पुरैव वा Now let us sing the whole sloka slowly. आस्ति तोत महरालये यदा शेषवक्त्र दहनोष्मनार्द्यते ईयते भवदु पाश्रयस्तदा वेदसः पदमतः पुरैव वा
Now again let us repeat the whole sloka slowly. Astitota maharalaye yada sheshavaktra daha noshmanardyate iyate bhavadu pashrayastada vedasaf pada matav puraiva va. Now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? Astitota maharalaye yada sesha vaktra dahanoshma nardyate iyate bhavadu pashrayastada vedasav padamadav puraivava. Sarvatra govinda nama sankirtanam govinda govinda guruvayurappa charanam.